Please like and subscribe Tanisha's Classics and press the bell icon. ॐ नमः शिवाय। अथ श्रीशिवसहस्रनामसूत्रमन्त्रस्य श्रीवासुदेव उवाच। ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिप्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्युरुवाच ब्रह्मप्रोक्तिर्ऋषिप्रोक्तिर्वेदवेदाङ्गसम्भवै सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहिते सत्ये सिद्धे सर्वार्थसाधकै ऋषिणा दण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्ते साधुभिख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्गं सर्वभूतहितं शुभं श्रुते सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यस्तत्परमं ब्रह्म ब्रह्मप्रोक्तं सनातनं वक्षे यदुकुलश्रेष्ठ शृणुष्वावहितो मम। वरयेनं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि यततद् ब्रह्म सनातनं। न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते। कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्नेन माधव किन्तु देवस्य महत संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्षे प्रसादात्तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्य स्तोतुमीश्वरः यथा तेनाभ्यनुज्ञातः स्तुतो वै स तदा मया। अनादिनिधनस्याहं जगद्योनेर्महात्मनः नाम्नां कच्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना। दशनामसहस्राणि यान्याह प्रपितामह तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतं गिरैः सारं यथा हेम पुष्पसारं यथा मधु घृतात्सारं यथा मण्डस्तथैत्सारमुद्धृतं। सर्वपापापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्दधानास्तिकाय च। नाश्रद्दधानरूपाय नास्तिकायाजितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्णनरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम् यं ज्ञात्वा अन्तकालेऽपि गच्छेत परमां गतिं। पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामह। सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः। ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप तेन तण्डीकृतोऽभवत्। स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम्। ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम्। तेजसामपि यत्तेजस्तपसामपि यत्तपः। शान्तीनामपि या शान्तिर्द्युतीनामपि या द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धीः। देवानामपि यो देवो ऋषीणामपि यत्स्वशीः। यज्ञानामपि यो यज्ञ शिवानामपि यः शिवः। रुद्राणामपि यो रुद्र प्रभा प्रभवतामपि। योगिनामपि यो योगी कारणानां च कारणम्। यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामिततेजसः। अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु। यश्रुत्वा मनुजव्याघ्र सर्वान् कामान् वाप्स्यसि। अथ श्रीशिवसहस्रनामस्तोत्रमन्त्रस्य। स्थिरस्थानु प्रभुर्भीम प्रवरो वरदो वर। सर्वात्मा सर्वविख्यात सर्व सर्वकरो भव। जटी चर्मी शिखी खड्गी सर्वांग सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहर प्रभु। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खचरो गोचरोर्दनः। अभिवाद्यो महाकर्म तपस्वी भूतभावनः। उन्मत्तवेष प्रच्छन्न सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः। पवित्रं च महाश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधि। सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः। चन्द्र सूर्य शनि केतुर्ग्रहो ग्रहपतिर्वरः। अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नगः। महातपा घोरतपा अदीनो दिनसाधकः। संवत्सर करो मन्त्र प्रमाणं परमं तप। योगी योजो महाबीजो महारेता महाबलः। सुवर्णरेता सर्वज्ञ सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः। विश्वरूप स्वयं श्रेष्ठो बलवीरो बलोगणः। गणकर्ता गणपतिर्दिग्वासा काम एव च। मन्त्रवित्परमो मन्त्र सर्वभावकरो हरः। कमण्डलूधरो धन्वी बाणहस्तकपालवान्। अशनिशतघ्नी खड्गी पट्टिशी चायुधी महान्। स्रुवहस्तसुरूपश्च तेजस्तेजस्करो निधिः। उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च। शृगालरूप सिद्धार्थो मुण्ड सर्वशुभङ्करः। अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः। त्रिजटी चिरवासाश्च रुद्रसेनापतिर्विभुः। अहश्चरो नक्तं च रस्तिग्ममन्युसुवर्चसः। गजहा दैत्यहा कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः। कालयोगी महानाद सर्वकामश्चतुष्पथः। निशाचर प्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधर स्वरभानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तक सर्वलालस। घोरो महातपापाशो नित्यो गिरिरोहो नभः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः। अधर्षणो धर्षणात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्थो जितो वरः। गम्भीरघोषा गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षपर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञ संयोगापीडवाहनः। तीक्ष्णतापश्च हर्यश्व सहाय कर्मकालवित्। विष्णुप्रसादितो यज्ञ समुद्रो वडवामुखः। हुताशन सहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धि सर्वविग्रह एव च। शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली। वेणवीपनवी ताली खली कालकटङ्कटः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः। प्रजापतिर्विश्वबाहुर्विभाग सर्वगोमुखः। विमोचन सुसरणो हिरण्यकवचोद्भवः। मेढ्रजो बलचारी च महीचारी श्रुतस्तथा। सर्वतुर्यनिनादी च सर्वतोद्यपरिग्रह। व्यालरूपो गुहावासी गुहो माली तरङ्गवित्। त्रिदश स्त्रीकालधृक्कर्म सर्वबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वास सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववास सर्वचारी दुर्वासा वासवोमरः। हेमो हेम करो यज्ञ सर्वधारी धरोत्तम। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः। सङ्ग्रहो निग्रह कर्ता सर्पचिरनिवासनः। मुख्यो मुख्य। मुख्यश्च देहश्च काहली सर्वकामदः सर्वकासप्रसादश्च सुबलो बलरूपधृत सर्वकामवरश्चैव सर्वद सर्वतोमुखः आकाशनिर्विरूपश्च निपातिह्यवशखगः रौद्ररूपोऽशुरादित्यो बहुरश्मि सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मनिरालोक संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठीभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भि चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वर कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दीकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्ष सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अव्यात्मानुगतो बलः इतिहाससकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरकलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवश्चक्र एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादसुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दन महामेघनिवासी च महाघोरो वशीकरः अग्निर्ज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणशङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो नीरवग्रह स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णसुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामातृ महानेत्रो निशालयः महान्तको महाकर्ण। महाहनुः। महानासो महाकम्बुर्महाग्रीव श्मशानभाक्। महावक्षा महोरस्को यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्ठश्च महामाय पयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमा महाकेशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकारो वृक्षकेतुर्नलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्ष सामास्य ऋक्सहस्रामितेक्षणः। यजोपादभुजो गुह्य प्रकाशो जङ्गमस्तथा। अमोघार्थप्रसादश्च अभिगम्य सुदर्शनः। उपकारप्रियः सर्वकनक काञ्चनच्छविः। नाभिर्नन्दीकरो भाव पुष्करस्थपति स्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरकालपूजितः। सगणो गणकारश्च भूतवाहनसारथी। भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रीशुक्लसम्पन्न शुचिर्भूतनिषेवितः। आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः। विशालशाखस्ताम्रोष्ठो जम्बूजालः सुनिश्चलः। कपिलः कपिश शुक्ल आयुश्चैवी परोपरः। गन्धर्वो ह्यदितिस्तार्क्ष सुविज्ञेयः सुशारदः। परश्वधायुधो देव अनुकारी सुबान्धवः। तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारी स कामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः शर्व शङ्कर शङ्करोधनः। अमरेशो महादेव विश्वदेव सुरारिहा। अहिर्बुन्धो निराभश्च चेकीतानो हविस्तथा। अजैकपाच कापालि त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतु स्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभाव सर्वगो वायुर्यमा सवितारवी। कुशम्बुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णविभावी च सर्वकामगुणावः। पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः। बलवांश्चोपशान्तश्च पुराण पुण्यचञ्चुरी। कर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः। देवदेव सुखासक्त सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः। वनिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः। सारग्रीवो महाजत्रुर्लोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः। सिंहनाद सिंहदंष्ट्र सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः। सारङ्गो नवचक्राङ्गकेतुमाली सभावनः। भूतालयो भूतपतिरहोरात्रमनिन्दितः। वाहिता सर्वभूतानां नीलयश्च विभुर्भवः। अमोघसंयतो ह्यश्वो भोजन प्राणधारणः। धृतिमान्मतिमान् दक्ष सकृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्राम गोचरमवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्चलः। आवेदनीय आदेश सर्वगन्धसुखावः। तोरणस्तारणो वात परिधिपतिखेचरः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिपतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायस्तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्र शुभाक्षो बहुकर्कशः। रत्नप्रभुतो रत्नाङ्गो महार्णवनिपानवित्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणोऽधिरोहश्च शीलधारी महायशाः। सेनाकल्पो महाकल्पो योगो युगकरो हरि। युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वपनपाद पण्डितो ह्यचलोपमः। बहुमालो महामाल शशिहर सुलोचनः। विस्तारो लवनः कूपस्त्रीयुग सफलोदयः। त्रिलोचनो विषन्नाङ्गो मणिविद्धो जटाधरः। बिन्दुर्विसर्ग सुमुख शर सर्वायुधः सह निवेदन सुखाजात सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थान सर्वकर्मणां मन्थानो बहुलो वायु सकल सर्वलोचनः तलस्तालकरस्थाली ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोक सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षककुभो वज्रो शतजिह्व सहस्रपात् सहस्रमूर्धा देवेन्द्र सर्वदेवमयो गुरुः सहस्रबाहु सर्वाङ्ग शरण्य सर्वलोककृत् पवित्रं त्रिककुन्मन्त्र कनिष्ठ कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चन्दनी पद्मनालाग्र सूरभ्युत्तरणो नरः कर्णिकार महास्त्रग्वीनीलमौली पिनाकधृत् उमापतिरुमाकान्तो जानवीद्रघुमाधवः वरो वराहो वरदो वरेण्य सुमहास्वनः महाप्रसादो दमन शत्रुहा श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साद्धर्षिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्ग सुसंक्षेपो विस्तर पर्ययो नरः ऋतु संवत्सरो मास पक्ष संख्या समापनः कला काष्ठालवा मात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामातृ देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणिः देवातिदेवो देवर्षि देवासुरवरप्रद देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो वीरजो निरजो मरः पीड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवर सूक्ष्म सर्वदेवमयो। देवस्तपोमयः सुयुक्तशोभनो वज्री प्रासानां प्रभो व्ययः गुह कान्तो निज सर्गपवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रु राजराजो निरामयः अभिरामसुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेव हरेणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थ सिद्धभूतार्थो चिन्त्य सत्यव्रतशुचि व्रताधीप परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत्। इति श्रीशिवसहस्रनामस्तोत्रम्। यथा प्रधानं भगवानिति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोतव्यमर्चं वन्द्यं च कः स्तोष्यति जगत्पतिम्। भक्तिं त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः शिवमेभिः स्तुवन् देवं नामभिपुष्टिवर्धनैः नित्ययुक्तशुचुर्भक्त प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्नेतेन तत्परं स्तूयमानो महादेव स्तुष्यते नियतात्मभिः भक्तानुकम्पि भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्या प्रधानतः आस्तिका श्रद्धानाश्च बहुभिर्जन्मभिस्तवेः भक्त्या ह्यनन्यमीशानं परं देवं सनातनं कर्मणा मनसा वाचा भावेनामिततेजसः शयाना जाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवं स्तुवन्तस्तूयमानाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिप्रजायते उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निश्चला रुद्रे भक्तिर्व्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भागवतचेतसः ये सर्वा भावानुगताः प्रपद्यन्ते महेश्वरं प्रपन्नवत्सलो देव संसारात् तान् समुद्धरेत् एवमन्ये विकुर्वन्ति देवा संसारमोचनं मनुष्याणां रतेनेवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदस्पतिः कृतीवासास्तुतः कृष्ण दण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च सबुद्धेत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ते य एकभक्त्या तु शङ्करं या गति साङ्ख्ययोगानां व्रजन्ते यां गतिं तदा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्त प्राप्नुयादीप्सितं फलम् एतद्रहस्य परमं ब्रह्मणो हरिसंस्थितं ब्रह्मा प्रोवाच शक्राय शक्रप्रोवाच मृत्यवे मृत्युप्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत्। महता तपसा प्राप्त स्तण्डिना ब्रह्मसद्मनि। तण्डिप्रोवाच शुक्राय गौतमाय च भार्गवः। वैवस्वताय मनवे गौतमः प्राह माधव। नारायणाय साध्याय समाधिष्ठाय धीमते। यमाय प्राह भगवान् साधो नारायणोच्युतः। नाचिकेताय भगवानाह वैवस्वतो यमः। मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत। मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन। तवाप्यहममित्रघ्न स्तवं दद्याम्यविश्रुतं। स्वर्ग्यमारोग्यमायुष्यं धन्यं वेदेन संमितं। नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसाः। पिशाचायातु धाना वा गुह्यका भुजगापि। यः पठेत शुचिपार्थ ब्रह्मचारी जितेन्द्रियः। अभग्नयोगो वर्षन्तु सोऽश्वमेधफलं लभेत्। इति श्रीमन्महाभारते अनुशासनपर्वणि दानधर्मपर्वणि 48 अध्यायः। श्रीमहादेवसहस्रनामस्तोत्रं समाप्तं। श्रीकृष्णार्पणमस्तु। श्रीशिवार्पणमस्तु।